न वेति विभाषा इदं संज्ञासूत्रं न च व च इति नवा नवौ न इत्यस्य अर्थः निषेधः वा इत्यस्य अर्थः विकल्पः तस्मात् सूत्रस्य अर्थः भवति निषेधविकल्पयोः विभाषा संज्ञा स्यात्। इदानीं जिज्ञासा वर्तते न वा इत्यनयोः निषेधविकल्पौ अर्थौ कथम्। यतो हि स्वरूपं शब्दस्य शब्दसंज्ञा इति सूत्रस्य प्रयुक्ते न वा शब्दयोः स्वरूपपरत्वात् न वा शब्दयोः विभाषा संज्ञा भवेत् तर्हि तयोः निषेधविकल्पौ अर्थौ कथम्। अस्य सूत्रं वर्तते सूत्रे इति ग्रहणात् अत्र इति शब्दः अर्थपरकः तस्य द्वाभ्यां सह अन्वयः तस्मात् अर्थः न इत्यस्य न इति शब्देन यो अर्थे गम्यते निषेधः वा इति शब्देन यो अर्थे गम्यते विकल्पः तद् न इति शब्देन यो अर्थः गम्यते निषेधः वा इति शब्देन यो अर्थः गम्यते विकल्पः तद् उभयस्य मिलितस्य विभाषा संज्ञा स्यात् इत्यर्थः। पुनश्च जिज्ञासा वर्तते न वा इत्यनयोः निषेधविकल्पार्थकरणस्य का आवश्यकता अर्थात् सूत्रे इति पदग्रहणस्य का आवश्यकता। अस्य उत्तरं वर्तते इति शब्दाभावे स्वरूपं शब्दस्य शब्दसंज्ञा इति सूत्रस्य प्रवृत्तौ न वा शब्दयोः विभाषा संज्ञाभावे विभाषा स्वेह इत्यादौ स्वी इत्यस्य स्थाने न वा आदेशो भवेत् तस्मात् अनिष्टरूपापत्ति इति ग्रहणे अयं दोषो न भवति। विभाषा त्रिविधः प्राप्त विभाषा अप्राप्त विभाषा त्रिविधात् प्राप्त विभाषा अप्राप्त विभाषा प्राप्ता प्राप्त विभाषा अर्थात उभयत्र विभाषा। उक्त सूत्रम उभयत्र विभाषार्थम उभयत्र विभाषायाः वर्णनात् पूर्वे प्राप्ता प्राप्त विभाषायाः विवेचनं मया क्रियते। प्राप्त विभाषा यथा तत्र प्राप्त विभाषा यथा विभाषाङ्गिष्योः अस्य उदाहरणं यूष्णी इति यूषन् शब्दात् ङी विभक्ति परे यूषन् इति स्थितिः। यूषन् घटक अल्लोपो नः इति सूत्रेण यूषन् घटक सकारोत्तरवर्ती अकारस्य लोपः प्राप्तः किन्तु विभाषाङ्गिष्योः इति सूत्रं प्रवर्तते अल्लोपो नः इति सूत्रस्य नित्यतया प्राप्त अकारलोपस्य विभाषाङ्गिष्योः इति सूत्रं वैकल्पिक पक्षे लोपविधानं कृतम्। अतः अल्लोपो नः इति सूत्रं प्राप्तं विभाषाङ्गिष्योः इति सूत्रेण वैकल्पिक पक्षे लोपविधानं कृतम्। अतः अत्र प्राप्त विभाषा। अप्राप्त विभाषायाः उदाहरणं वर्तते जराया जरसंयतरस्याम् अप्राप्त विभाषायाः उदाहरणं वर्तते जराया जरसंयतरस्याम् अजादौ विभक्तौ परे वैकल्पिक पक्षः जरस आदेशो भवति। उभयत्र विभाषायाः उदाहरणं प्रथमचर्मतयाल्पार्धकतिपयनिमास्य वैकल्पिक पक्षे लोप जरस आदेशो भवति। अत्र नित्यतया किमपि सूत्रं न प्राप्तम्। तत्र नित्यतया गुरुजी भूल रहे जराया अजादि विभक्तौ परतः न प्राप्तं यथा विभाषाङ्गिष्योः अल्लोपो नः किन्तु जराौ इत्यस्थले जराया जरसंयतरस्याम् इति सूत्रेण नित्यतया न प्राप्तम्। अतः अत्र अप्राप्त विभाषा। प्राप्त विभाषायाः उदाहरणं वर्तते प्रथमचर्मतयाल्पार्धकतिपयनिमाश्च। अत्र
प्रथमचरमादि शब्दमादाय अत्र अप्राप्त विभाषा सर्वादीनि नियमं वर्जयित्वा अत्र अप्राप्त विभाषा नियम इत्यत्र तु प्राप्त विभाषा यतोहि पूर्वे सर्वादीनि सर्वनामानि इति सूत्रेण नियमम् इत्यत्र पाठः अस्ति नियमम् इत्यत्र तु प्राप्त विभाषा प्रथमचर सर्वविश्व उभय डतर डतम अन्यतर इतरत्वत त्व नियम समशीम पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायां संज्ञायां सर्वादीनि सर्वनामानि इति सूत्रेण नियमम् इत्यत्र पाठः अस्ति नियमम् इत्यत्र प्राप्त विभाषा उक्तसूत्रेण प्रथमचरमादि अप्राप्त विभाषा नियमम् इत्यत्र तु प्राप्त विभाषा किंचित् पक्षे प्राप्त विभाषा किंचित् अप्राप्त विभाषा अर्थात प्राप्त विभाषा यानी अस्माकं न वेत्ति विभाषा अत्र यथा भयोन्यतरस्यां उदाहरण किमस्ति वाग्गरी अत्र अन्यतरस्यां लिखितमस्ति तर्हि अन्यतरस्याम् इत्यस्य विकल्पार्थः कः न वेत्ति विभाषा त्वया उक्तमासीत् इति शब्दस्य नकारेण सायोगः अस्ति एवञ्च बकारेण सा नीति वेति लोके शब्दपराः शास्त्रे शब्दाः अर्थपराः नहीं लोके शब्दाः अर्थपराः शास्त्रे शब्दाः शब्दपराः इति प्रयोगात् विपरीतार्थो भवति लोके शब्दाः शब्दपराः शास्त्रे शब्दाः अर्थपराः इति कृत्वा इति आगत्य न शब्देन निषेधार्थः गृहीतः वा पदेन विकल्प निषेधोभयोः किं जातं विभाषा संज्ञा परन्तु यत्र अस्माकम् अन्यतरस्यां तर्हि अत्र कथम् एका न्यायः मया उक्ता आसीत् अक्षगोलकन्यायेन एकाक्षिगोलकन्यायेन इदानीं कुत्र इति गच्छति गुरुजी जी तर्हि किं भविष्यति विभाषेति नेति वेति यदा विभाषेति तस्य विभाषा वाचक समेषां शब्दानां विभाषार्थकस्य किं भवति इदानीं विभाषार्थकस्य तर्हि विभाषापदेन यदा न विभाषासंज्ञा तर्हि नवयोर् अन्यतरस्यापि संज्ञा तथैव नवयोर्वापि संज्ञा विकल्पः इति एकाक्षी गोलकन्यायेन कुत्र कुत्र विभाषा इत्यत्रापि नेति इत्यत्र सम्यक्